ॐ ह्रीं दुं जातवेदसे सुनवाम सोममरातीयतः निदहाति वेदः स नः पर्षदति दुर्गानि विश्वनावेव सिन्धुन्दुरितात्यग्निः दुं ह्रीं ॐ ह्रीं दुं जातवेदसे सुनवाम सोममरातीयतः निदहाति वेदः स नः पर्षदति दुर्गानि विश्वनावेव सिन्धुन्दुरितात्यग्निः दुं ह्रीं ॐ ह्रीं दुं जातवेदसे सुनवाम सोममरातीयतः निदहाति वेदः स नः पर्षदति दुर्गानि विश्वनावेव सिन्धुन्दुरितात्यग्निः दुं ह्रीं ॐ ह्रीं दुं जातवेदसे सुनवाम सोममरातीयतः निदहाति वेदः स नः पर्षदति दुर्गानि विश्वनावेव सिन्धुन्दुरितात्यग्निः दुं ह्रीं ॐ ह्रीं दुं जातवेदसे सुनवाम सोममरातीयतः निदहाति वेदः स नः पर्षदति दुर्गानि विश्वनावेव सिन्धुन्दुरितात्यग्निः दुं ह्रीं ॐ ह्रीं दुं जातवेदसे सुनवाम सोममरातीयतः निदहाति वेदः स नः पर्षदति दुर्गानि विश्वनावेव सिन्धुन्दुरितात्यग्निः दुं ह्रीं ॐ ह्रीं दुं जातवेदसे सुनवाम सोममरातीयतः निदहाति वेदः स नः पर्षदति दुर्गानि विश्वनावेव सिन्धुन्दुरितात्यग्निः दुं ह्रीं ॐ ह्रीं दुं जातवेदसे सुनवाम सोममरातीयतः निदहाति वेदः स नः पर्षदति दुर्गानि विश्वनावेव सिन्धुन्दुरितात्यग्निः दुं ह्रीं ॐ ह्रीं दुं जातवेदसे सुनवाम सोममरातीयतः निदहाति वेदः स नः पर्षदति दुर्गानि विश्वनावेव सिन्धुन्दुरितात्यग्निः दुं ह्रीं ॐ ह्रीं दुं जातवेदसे सुनवाम सोममरातीयतः निदहाति वेदः स नः पर्षदति दुर्गानि विश्वनावेव सिन्धुन्दुरितात्यग्निः दुं ह्रीं ॐ ह्रीं दुं जातवेदसे सुनवाम सोममरातीयतः निदहाति वेदः स नः पर्षदति दुर्गानि विश्वनावेव सिन्धुन्दुरितात्यग्निः दुं ह्रीं ॐ ह्रीं दुं जातवेदसे सुनवाम सोममरातीयतः निदहाति वेदः स नः पर्षदति दुर्गानि विश्वनावेव सिन्धुन्दुरितात्यग्निः दुं ह्रीं ॐ ह्रीं दुं
जातवेदसे सुनवाम सोममराति यतः निदहाति वेदः स नः पर्षदति दुर्गानि विश्वनावेव सिन्धुन्दुरितात्यग्निः दुं ह्रीं ॐ ह्रीं दुं जातवेदसे सुनवाम सोममराति यतः निदहाति वेदः स नः पर्षदति दुर्गानि विश्वनावेव सिन्धुन्दुरितात्यग्निः दुं ह्रीं ॐ ह्रीं दुं जातवेदसे सुनवाम सोममराति यतः निदहाति वेदः स नः पर्षदति दुर्गानि विश्वनावेव सिन्धुन्दुरितात्यग्निः दुं ह्रीं ॐ ह्रीं दुं जातवेदसे सुनवाम सोममराति यतः निदहाति वेदः स नः पर्षदति दुर्गानि विश्वनावेव सिन्धुन्दुरितात्यग्निः दुं ह्रीं ॐ ह्रीं दुं जातवेदसे सुनवाम सोममराति यतः निदहाति वेदः स नः पर्षदति दुर्गानि विश्वनावेव सिन्धुन्दुरितात्यग्निः दुं ह्रीं ॐ ह्रीं दुं जातवेदसे सुनवाम सोममराति यतः निदहाति वेदः स नः पर्षदति दुर्गानि विश्वनावेव सिन्धुन्दुरितात्यग्निः दुं ह्रीं ॐ ह्रीं दुं जातवेदसे सुनवाम सोममराति यतः निदहाति वेदः स नः पर्षदति दुर्गानि विश्वनावेव सिन्धुन्दुरितात्यग्निः दुं ह्रीं ॐ ह्रीं दुं जातवेदसे सुनवाम सोममराति यतः निदहाति वेदः स नः पर्षदति दुर्गानि विश्वनावेव सिन्धुन्दुरितात्यग्निः दुं ह्रीं ॐ ह्रीं दुं जातवेदसे सुनवाम सोममराति यतः निदहाति वेदः स नः पर्षदति दुर्गानि विश्वनावेव सिन्धुन्दुरितात्यग्निः दुं ह्रीं